श्रीगणेशाय नमः। अथ श्रीलक्ष्मीनारायण कवचम्। श्रीभैरव उवाच। अधुना देवि वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतम् रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मालोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजोनिधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च बलवान् लोके वरुणो यादसाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादिश्च किं वक्ष्येऽहमतः परं कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्री लक्ष्मीनारायणकवचस्य शिवः ऋषिः त्रिष्टुप्छन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मीविष्णुः समन्ततः ह्सौः नेत्रीवता लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः अं आं ईं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं ह्सौः लक्ष्मी नृसिंहकः ॐ ॐ अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः टं ठं डं ढं कटिं पातु नारायणाय नायकः तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातु जङ्घे ह्सौः लक्ष्मी गदाधरः शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत् लं क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् अङं यं अणं नं मं मे पातु लक्ष्मी सह सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु यमो मां दक्षिणे पातु नैररित्यां निररितिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत् उत्तरे धनदः पायात् ऐशान्यामीश्वरोऽवतु वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु
दिगीषाः परमार्थदाः अनन्तः पात्वधो नित्यम् ऊर्ध्वे ब्रह्मावताच्च मां दशदिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरोऽवतात् सायं निषादौ नरसिंहकः सङ्कर्षणोर्धरात्रिव्यात् प्रभाते व्यात्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं ह्सौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः ह्रीं ह्रीं ह्यः ह्सौः ह्सौः वह्निर्वतान् माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 शशसाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्येल् लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठेन्नित्यं कवचं मनमुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं स साधकः गन्धाष्टकेन विलिखित रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेत् गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः गुरुपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात् परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् अथ श्रीचन्द्रकवचम् अस्य श्रीचन्द्रकवच स्तोत्रमन्त्रस्य गौतमऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु निशापतिः प्राणं क्षपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः
कटिं पातु सुधाकरः ऊरुतारापतिः पातु मृगाङ्को जानुनि सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्दूखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। अधुना देवि वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मालोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रर्मास्तारकेश्वरः वायुश्च बलवान् लोके वरुणो यादसाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादिश्च किं वक्ष्येऽहमतः परं कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्री लक्ष्मीनारायणकवचस्य शिवः ऋषिः त्रिष्टुप्छन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मीविष्णुः समन्ततः ह्सौः नेत्रीवता लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः अं आं ईं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं ह्सौः लक्ष्मी नृसिंहकः ॐ ॐ अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः टं ठं डं ढं कटिं पातु नारायणाय नायकः तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातु जङ्घे ह्सौः लक्ष्मी गदाधरः शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत् लं क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् अङं यं अणं नं मं मे पातु लक्ष्मी सह सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु यमो मां दक्षिणे पातु नैररित्यां निररितिश्च मां वरुणः पश्चिमे व्यान्मां
वायव्येवतु मां मरुत् उत्तरे धनदः पायात् ऐशान्यामीश्वरोऽवतु वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीषाः परमार्थदाः अनन्तः पात्वधो नित्यम् ऊर्ध्वे ब्रह्मावताच्च मां दशदिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरोऽवतात् सायं निषादौ नरसिंहकः सङ्कर्षणोर्धरात्रिव्यात् प्रभाते व्यात्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं ह्सौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः ह्रीं ह्रीं ह्यः ह्सौः ह्सौः वह्निर्वतान् माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 शशसाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्येल् लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठेन्नित्यं कवचं मनमुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं स साधकः गन्धाष्टकेन विलिखित रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेत् गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः गुरुपदे शतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात् परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् अथ श्रीचन्द्रकवचम् अस्य श्रीचन्द्रकवच स्तोत्रमन्त्रस्य गौतमऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु निशापतिः प्राणं क्षपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः
स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरू तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्दूखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भव। अधुना देवि वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मालोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च बलवान् लोके वरुणो यादसाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादिश्च किं वक्ष्येऽहमतः परं कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्री लक्ष्मीनारायणकवचस्य शिवः ऋषिः त्रिष्टुप्छन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवो वतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मीविष्णुः समन्ततः ह्सौः नेत्रीवता लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः अं आं ईं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं ह्सौः लक्ष्मी नृसिंहकः ॐ ॐ अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः टं ठं डं ढं कटिं पातु नारायणाय नायकः तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातु जङ्घे ह्सौः लक्ष्मी गदाधरः शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत् लं क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् अङं यं अणं नं मं मे पातु
लक्ष्मीशः सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु यमो मां दक्षिणे पातु नैररित्यां निररितिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत् उत्तरे धनदः पायात् ऐशान्यामीश्वरोऽवतु वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीषाः परमार्थदाः अनन्तः पात्वधो नित्यम् ऊर्ध्वे ब्रह्मावताच्च मां दशदिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरोऽवतात् सायं निषादौ नरसिंहकः सङ्कर्षणोर्धरात्रे व्यात् प्रभाते व्यात्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं ह्सौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः ह्रीं ह्रीं ह्यः ह्सौः ह्सौः वह्निर्वतान् माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 शशसाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्येल् लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठेन्नित्यं कवचं मनमुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं स साधकः गन्धाष्टकेन विलिखित रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेत् गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः गुरुपदे शतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात् परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् अथ श्रीचन्द्रकवचम् अस्य श्रीचन्द्रकवच स्तोत्रमन्त्रस्य गौतमऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं
भालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु निशापतिः प्राणं क्षपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरू तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्दूखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। अधुना देवि वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मालोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च बलवान् लोके वरुणो यादसाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादिश्च किं वक्ष्येऽहमतः परं कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्री लक्ष्मीनारायणकवचस्य शिवः ऋषिः त्रिष्टुप्छन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवो वतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मीविष्णुः समन्ततः ह्सौः नेत्रीवताल्लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः अं आं ईं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं ह्सौः लक्ष्मी नृसिंहकः ॐ ॐ अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः टं ठं डं ढं कटिं पातु नारायणाय नायकः तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातु जङ्घे
ह्यसौ लक्ष्मीगदाधरः शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मीरथाङ्गभृत् लंक्षः पादौ सदा पातु मूलं लक्ष्मीसहस्रपात् अङं यम् अणं नं मं मे पातु लक्ष्मीशः सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु यमो मां दक्षिणे पातु नैररित्यां निररितिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत् उत्तरे धनदः पायात् ऐशान्यामीश्वरोऽवतु वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीषाः परमार्थदाः अनन्तः पात्वधो नित्यम् ऊर्ध्वे ब्रह्मावताच्च मां दशदिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरोऽवतात् सायं निषादौ नरसिंहकः सङ्कर्षणोर्धरात्रे व्यात् प्रभाते व्यात्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं ह्सौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः ह्रीं ह्रीं ह्यः ह्सौः ह्सौः वह्निर्वतान् माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 शशसाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्येल् लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठेन्नित्यं कवचं मनमुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं स साधकः गन्धाष्टकेन विलिखित रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेत् गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुनविजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः गुरुपदे शतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात् परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् अथ श्रीचन्द्रकवचम् अस्य श्रीचन्द्रकवचस्तोत्रमन्त्रस्य गौतमऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः
समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशी पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु निशापतिः प्राणं क्षपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरू तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्दूखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। अधुना देवि वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मालोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः वायुश्च बलवान् लोके वरुणो यादसाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादिश्च किं वक्ष्येऽहमतः परं कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्री लक्ष्मीनारायणकवचस्य शिवः ऋषिः त्रिष्टुप्छन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवो वतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः ह्सौः नेत्रीवताल्लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः अं आं ईं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं ह्सौः लक्ष्मी नृसिंहकः ॐ ॐ अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः टं ठं डं ढं कटिं पातु
नारायणाय नायकः तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातु जङ्घे ह्सौः लक्ष्मी गदाधरः शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत् लं क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् अङं यं अणं नं मं मे पातु लक्ष्मी सह सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु यमो मां दक्षिणे पातु नैररित्यां निररितिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत् उत्तरे धनदः पायात् ऐशान्यामीश्वरोऽवतु वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीषाः परमार्थदाः अनन्तः पात्वधो नित्यम् ऊर्ध्वे ब्रह्मावताच्च मां दशदिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरोऽवतात्सायं निषादौ नरसिंहकः सङ्कर्षणोर्धरात्रिव्यात् प्रभाते व्यात्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं ह्सौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः ह्रीं ह्रीं ह्यः ह्सौः ह्सौः वह्निर्वतान् माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 शशसाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्येल् लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठेन्नित्यं कवचं मनमुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं स साधकः गन्धाष्टकेन विलिखित रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेत् गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुनविजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः गुरुपदे शतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात् परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्
अथ श्रीचन्द्रकवचम् अस्य श्रीचन्द्रकवचस्तोत्रमन्त्रस्य गौतमऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु निशापतिः प्राणं क्षपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरू तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्दूखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्।